श्रीवटुकभैरवकवचं महादेव उवाच। प्रीयतां भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं। म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च। शृङ्गेशलीलवज्रेषु ज्वरादिव्याधिवहनिषु। देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं। गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप् श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः। पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मा कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायात् दीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तुलाकिनी श्रुतः। पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा। महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत् कवचमीशान तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां। भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो। कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे। धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरव संस्थितिः। न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं। म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च। शृङ्गेशलीलवज्रेषु
ज्वरादिव्याधिवहनिषु देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् दीशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा महाकालो वतु सेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्ष्यां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गेशलीलवज्रेषु ज्वरादिव्याधिवहनिषु देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः
ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां माकपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायात् ईशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तुलाकिनी श्रुतः। पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा। महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत् कवचमीशान तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नः परिभूयते। मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां। भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो। कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः। धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरव संस्थितिः। न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं। म्रियन्ते साधकायेन विना श्मशानभूमिषु। रणेषु चातिघोरेषु महामृत्युभयेषु च। शृङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु। देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं। गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप् छन्दः। श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु
उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनी श्रुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा महाकालो वतु सीत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्ष्यां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप् श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः
वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजास्तथा महाकालो वतुस्सेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्ष्यां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गेशलीलवज्रेषु ज्वरादिव्याधिवहनिषु देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप् श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां माकपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् दीशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु
पशूनश्वान् गजांस्तथा महाकालो वतुस्सेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशानं तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गेशलीलवज्रेषु ज्वरादिव्याधिवहनिषु देव्योवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा विनियोगः ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायादीशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनी श्रुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालो वतुस्सेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशानं तव स्नेहात् प्रकाशितं
नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्ष्यां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते। मन्त्रेण रक्ष्यते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरे धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरव संस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं। नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः।